अध्याय का शीर्षक है प्रकृति के 3 गुण। श्लोक संख्या 5 ना। सत्वं रजः तमः इति गुणः प्रकृति संभवः। सत्वं रजस्तम इति गुणः सत्वं रजस्तम इति प्रकृति संभवः। गुणः प्रकृति संभवः। निबध्नन्ति महाबाहो देहिनम् अव्ययम्। निबध्नन्ति महाबाहो देहिनम् अव्ययम्। देहिनम् अव्ययम्। सत्वं रजस्तम इति गुणः सत्वं रजस्तम इति प्रकृति संभवः। गुणः प्रकृति संभवः। निबध्नन्ति महाबाहो देहिनम् अव्ययम्। देहिनम् अव्ययम्। सत्वं रजस्तम इति गुण प्रकृति संभवः। गुणः प्रकृति संभवः। निबध्नन्ति महाबाहो देहिनम् अव्ययम्। देहिनम् अव्ययम्। हम लोग बोलेंगे एक माता जी बस 2 सत्वं रजस्तम इति गुणः प्रकृति संभवः। गुणः प्रकृति संभवः। निबध्नन्ति निबध्नन्ति महाबाहो महाबाहो देहिनम् अव्ययम्। देहिनम् अव्ययम्। माता जी लोग एक माता जी बोले सत्वं रजतम इति सत्वं रजस्तम इति गुणा प्रकृति संभवः। गुणः प्रकृति संभवः। निबध्नन्ति महाबाहो देहिनम् अव्ययम्। देहिनम् अव्ययम्। शब्दार्थ